तदेव कानि सन्ति कौस्तः इत्यस्य व्याख्यानम् अभवत् इति मन्ये। सत्यं खलु? भवतु नाम। अनन्तरं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। अग्रे किं सूत्रं वर्तते? अग्रे किं एकः पूर्वपरयोः इत्यस्ति खलु? हाँ, सत्यम्। एकः पूर्वपरयोः इत्यधिकृत्य इति। अधिकृत्य अर्थात् अधिकारसूत्रमिदम्। एकः पूर्वपरयोः इति। यद्यपि पूर्वम् आदेशः इत्यागतः खलु? आदेशः इति इकः स्थाने यण् स्यात्, यणादेशः स्यात् इत्यभिप्रायः। अत्रापि आदेशः, आदेशे द्वैविध्यं वर्तते। आदेशः इति एकादेशः इति। आदेशः एकादेशः अर्थात् इको यणचि इति सूत्रेण यः आदेशः आगतः सः आदेशः एव। अन्यत्र इदानीं रमा ईशः इत्यस्ति। रमा ईशः इत्यवस्थायां रमा इत्यत्र आकारस्य एवं ईकारस्य उभयोः स्थाने एकः आदेशः भवति, सः एकादेशः इति कथ्यते। एकारः आदेशः आगत्य रमेशः इति रूपं सिद्ध्यति। एवञ्च यत्र अवगतं वा? यत्र तावत् एकस्य वर्णस्य आदेशः भवति सः आदेशः इति शब्देन व्यवह्रियते। वर्णद्वयस्य स्थाने यदि आदेशः भवति तर्हि एकादेशः इति शब्देन व्यवह्रियते इत्यभिप्रायः। अत्र अधिकारसूत्रमिदम् एकः पूर्वपरयोः, पूर्वस्य एवं परस्य च उभयोः अपि एकः आदेशः भवति इति अधिकारसूत्रमिदम्। अत्र आद्गुणः इत्यस्ति सूत्रम्। आद्गुणः तस्य अधिकारसूत्रस्य प्रयोजनं कुत्र वर्तते इति, कुत्र अनुवर्तते तत् इति प्रदर्शयति। आद्गुणः इति। आत् इत्यत्र विद्यमान आकारः यद्यपि अशब्दस्य अ इति शब्दस्य पञ्चमी विभक्ति एकवचनं वर्तते। पंचमी विभक्ति एकवचनम्। अतः आत् इत्यत्र न तपरकरणं कृतम् इत्यभिप्रायः। तत्र तपरस्तत्कालस्य इति सूत्रस्य प्रवृत्तिः न भवति। कुतः? अत्र न तपरग्रहणं कृतं वर्तते, अपि तु पंचमी विभक्तौ विद्यमानतकारः श्रूयते तत्र, तावदेव। एवञ्च सूत्रस्य अर्थः एवं भवति। अवर्णात् अचि परे पूर्वपरयोः एकः गुणः आदेशः स्यात् संहितायाम् इत्यपि अधिकारसूत्रं। तथा च तस्य उदाहरणं भवति उप इन्द्रः इति। अत्र एकपूर्वपरयोः इति सूत्रम् अनुवर्तते। आत् इत्यस्य अवर्णात् इत्यस्ति। एवं अचि इति इको यणचि इति सूत्रेण अचि इत्यनुवर्तते। तथा च अवर्णात् अचि परे पूर्वपरयोः गुणः आदेशः स्यात् संहितायाम् इत्यधिकारः वर्तते। तथा च उपेन्द्रः इत्यत्र उप प्लस् इन्द्रः इत्यवस्थायाम् उप इत्यत्र विद्यमान अकारः अवर्णः, तस्मात् परे अज्वर्णः नाम इन्द्रः इत्यत्र विद्यमान इकारः। तथा च अनयोः वर्णयोः पूर्वपरयोः गुणः एकः गुणः आदेशः स्यात्। एकः गुणः आदेशः, एकः गुणः नाम गुणसम्नकवर्णादेशः भवति इत्यभिप्रायः। गुणसम्नकवर्णः नाम कः भवति? अदेङ्गुणः इति सूत्रे अकारः एवं एकारः ओकारश्च गुणवर्णाः इत्युक्तवन्तः। तत्र कः आदेशः भवति इति प्रश्ने अकारस्य कण्ठस्थानं वर्तते, इकारस्य तालुस्थानं वर्तते। तथा च स्थानसाम्यात् स्थानेन्तरतमः इति स्थानसाम्यात् तत्र कः वर्णः भवति? अकारः न भवितुं शक्यते। कुतः? तालुस्थानस्य अभावात्।
एवम् ओकारः अपि न भवति। कुतः? तत्र कण्ठोष्ठस्थानं वर्तते, न तु तालुस्थानम्। अतः कण्ठ एवं तालुस्थान उभयमपि भवति एकारस्य। तथा च एकारः एव आदेशः आगच्छति इति कृत्वा उपेन्द्रः इति रूपं सिद्ध्यति इत्यभिप्रायः। एवमेव रमेशः इत्यस्ति। रमेशः इत्यत्रापि रमा प्लस् ईशः इत्यवस्थायाम् आकारस्य ईकारस्य च एकारः एव आदेशः भवति स्थानसाम्यात्। एवं गङ्गोदकम् इत्यस्ति। गङ्गोदकम् इत्यत्र गङ्गा प्लस् उदकम् इति पदच्छेदः। तत्र गङ्गा प्लस् उदकम् इत्यत्र गङ्गा इत्यत्र गकारोत्तर आकारः श्रूयते। तस्मात् परे अज्वर्णः नाम उदकम् इत्यत्र विद्यमान उकारः। तथा च अनयोः अनेन सूत्रेण अवर्णात् अचि परे पूर्वपरयोः एकः गुणः नाम गुणसम्नकवर्णः आदेशः भवति चेत् कः भवति? अत्र आकारस्य कण्ठस्थानं वर्तते, एवम् उकारस्य ओष्ठस्थानं वर्तते। तथा च तत्र कण्ठोष्ठस्थान वर्णः नाम कः? कण्ठोष्ठस्थानवर्णः नाम न तत्र एकारः भवति, अकारो वा भवति, अपि तु कः वर्णः भवति इत्युक्ते ओकारः एव भवति। ओकारः भवति इति कृत्वा तस्थाने ओकारादेशः भवति। कण्ठोष्ठस्थानवर्णः ओकारः। तथा च गङ्गोदकम् इति रूपं सिद्ध्यति इत्यभिप्रायः। एवम् अनन्तरं तत्र कोलाहलः वर्तते। अन्यत्र कुत्रापि उपवेष्टुं शक्यते वा? कोलाहलः वर्तते, डिस्टर्ब् भवति। अन्यत्र स्थानं नास्ति वा भवताम्? एवं वैफै मध्ये समस्या भवति वा? भवतु उपविशन्तु। तत्र यदि द्वारं वर्तते चेत् तत्र डोर् वर्तते चेत् क्लोस् करोतु। क्लोस् कृतं वा? म्यूट् करोति चेत् भवतां श्रवणं भवति वा? भवतु नाम तर्हि अत्र इदानीं अन्यत् सूत्रम् इदानीं किमिति कृष्णारुद्धिः इत्यस्ति। कृष्णारुद्धिः इत्यवस्थायाम् अत्रापि गुणः भवति इति। तत्र गुणः भवति इत्युक्ते केन सूत्रेण? आद्गुणः इति सूत्रेण। आद्गुणः इति सूत्रे एवमेव वक्ति अवर्णात् अचिपरे पूर्वपरयोः एकः गुणः आदेशः स्यात् संहितायाम् इति। तथा च कृष्ण इत्यत्र नकारोत्तर अकारः वर्तते, स च वर्णः अवर्णः। तस्मात् परे अज्वर्णः नाम ऋद्धिः इत्यत्र विद्यमान ऋकारः। अनयोः वर्णयोः गुणसम्नकवर्णः आदेशः भवति इत्युक्ते गुणसम्नकवर्णः कः भवति? तत्र कः भवति इत्युक्ते एकारः भवितुं न शक्यते। कुतः? एकारस्य कण्ठस्थानं वर्तते, एवं तालुस्थानं वर्तते। परन्तु अत्र कृष्ण इत्यत्र नकारोत्तर अकारस्य कण्ठस्थानं, ऋद्धिः इत्यत्र विद्यमान ऋकारस्य मूर्धस्थानं विद्यते। तथा च कण्ठमूर्धस्थानवर्णकः गुणवर्णः नाम कः भवति? एकारः अपि न भवति, ओकारः अपि न भवति, परन्तु केवलं कण्ठस्थानिकवर्णः भवति अकारः। कः आदेशः भवति इत्युक्ते तदर्थं सूत्रकारः महर्षिपाणिनिः यथा
ಕಂಠ ಏವಂ ಮೂರ್ಧಸ್ಥಾನಿಕವರ್ಣಃ ಆದೇಶಃ ಸ್ಯಾತ್ ತಥಾ ವ್ಯವಸ್ಥಾಂ ಕರೋತಿ. ಯಯಾ ವ್ಯವಸ್ಥಯ ಕಂಠಮೂರ್ಧಸ್ಥಾನಿಕವರ್ಣಃ ಆದೇಶಃ ಸ್ಯಾತ್ ತದ್ವತ್ ವ್ಯವಸ್ಥಾಂ ಕರೋತಿ, ತಾದೃಶವ್ಯವಸ್ಥಾಂ ಕರೋತಿ. ತದರ್ಥಂ ಏಕಂ ಸೂತ್ರಂ ಆರಭತೆ ಮಹರ್ಷಿಃ ಉರಣ್ ರಪರಃ ಇತಿ. ಉರಣ್ ರಪರಃ ಇತಿ. ಅತ್ರ ಇದಂ ಸೂತ್ರಂ ತ್ರಿಪದಾತ್ಮಕಂ ಸೂತ್ರಂ ವರ್ತತೆ. ಉಹು ಅಣ್ ರಪರಃ ಇತಿ. ಉಹು ಅಣ್ ರಪರಃ ಇತಿ. ಉಹು ಇತಿ ಯಃ ವರ್ಣಃ ಶ್ರೂಯತೆ ಸಹ ಋಕಾರಸ್ಯ ಷಷ್ಠೀ ವಿಭಕ್ತಿಃ. ಋಕಾರಸ್ಯ ಷಷ್ಠೀ ವಿಭಕ್ತಿಃ ಅರ್ಥಾತ್ ಧಾತೃ ಇತಿ ಶಬ್ದಃ ಭವತಿ ಚೇತ್ ಧಾತೃಶಬ್ದಸ್ಯ ಷಷ್ಠೀ ವಿಭಕ್ತೌ ಏಕವಚನೆ ಕಿಂ ರೂಪಂ ಭವತಿ? ಧಾತುಃ ಇತಿ ರೂಪಂ ಭವತಿ. एवञ्च ऋकारः षष्ठी विभक्तौ एकवचने उः इति रूपं भवति. तथा च तत्र किं भवति? उः अण् रपरः इत्युक्ते अत्र ऋकारस्य इति. ऋकारस्य इति उक्ते ऋकारस्थाने यः अण् सः रपरः इति. ऋकारस्य इति षष्ठी विभक्तिः. यत्र षष्ठी निर्देशः क्रियते तत्र अनिर्धारितसम्बन्धविशेषा षष्ठी स्थाने योगा बोध्य इति स्थाने षष्ठी स्थाने योगा इति इत्यत्र उक्तम्. अतः स्थाने इति अर्थात् तत्स्थाने नाम ऋकारस्य स्थाने यः अण् इति सूत्रे वर्तते सः रपरः प्रवर्तते, रपरः भवति इति अभिप्रायः. तत्र यद्यपि ऋ इत्युक्ते पूर्वमेव उक्तं वर्तते तत् स्मारयाम्यहं. ऋकारः 30 संज्ञा इत्युक्तवन्तः. कुतः ऋ वर्णयोः मितः सावर्ण्यं वाच्यम् इति पूर्वं वार्तिकेन उक्तं वर्तते. अतः ऋकारस्य 18 प्रभेदाः एवं लकारस्य 12 प्रभेदाः मिलित्वा 30 प्रभेदाः भवन्ति. एवञ्च उः इत्युक्ते ऋकारस्थाने एवं लकारस्थाने इत्यप्यर्थः भवति. तत्स्थाने इत्युक्ते ऋकारस्थाने यः अण् एवं ऋकारस्थाने यः अण् सः रपरः भवति इति. रपरः नाम रा इत्यस्य प्रत्याहारः वर्तते. यद्यपि तत्र पूर्वमेव वयम् उक्तवन्तः स्मः. तत्र किमित्युक्ते रा इत्यत्र किम् अवर्णेन सह उच्चार्यमाणः रेपः रलयोः संज्ञा इत्युक्तवन्तः वयं. तथा च रलयोः अर्थात् रा इत्यत्र विद्यमान लण्सूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेपः अर्थात् लण्सूत्रस्थ अवर्णः नाम रा इत्यत्र रेपोत्तर अकारः लण्सूत्रस्थ अवर्णः एवमेव रेपः. तथा च रा इति अत्र प्रत्याहारः वर्तते, रप्रत्याहारः. सः रपरः नाम रप्रत्याहारः भवति इत्यर्थः. रहपरः यस्मात् सः इति. तथा च एवं सूत्रार्थं सम्पन्नम्. इदानीं तत्स्थाने यः अण् सः रपरः सन्नेव प्रवर्तते इति. तथा च कृष्णा ऋद्धिः इत्यत्र नकारोत्तर अकारस्य एवं ऋकारस्थाने च यः प्रवर्तते वर्णः अवर्णः सः रपरः प्रवर्तते. तथा च रपरः भवति चेत् इदानीं र इत्यस्य रेपस्य किं स्थानं वर्तते? रेपस्य स्थानं मूर्धस्थानम्, अकारस्य स्थानं कण्ठस्थानं. तथा च कण्ठमूर्धस्थानिकवर्णः आदेशः भवति. तादृशव्यवस्थां कृतवान् महर्षिः. तथा च किं भवति? कृष्णऋद्धिः इत्यत्र अर् इत्यादेशः भवति. तथा च कृष्णर्धिः इति रूपं सिद्ध्यति इत्यभिप्रायः आन्तरतम्यात् इति. तथा च एवं तवल्कारः इत्यत्रापि तव प्लस् लृकारः इत्यस्ति. तव प्लस् लृकारः. तव इत्यत्र वकारोत्तर अकारः अज्वर्णः अवर्णः एवं लृकारः इत्यत्र विद्यमानः अज्वर्णः वर्तते.
पूर्वपरयोः एकः गुणः आदेशः नाम लृकारस्य स्थाने प्रवर्तते यः अकारः अल्वर्णः अण्वर्णः नाम सः रपरः भवति। रपरः नाम यदि लृकारः भवति चेत् रा इति प्रत्याहारे रेपः वर्तते एवं लकारः वर्तते। लृ स्थाने यदि प्रवर्तते चेत् अण्वर्णः तदा स्थानसाम्यात् किं भवति तत्र अल् इत्यादेशः भवति। कुतः लृकारस्य स्थानं लृतुलसानां दन्ताः इत्युक्तत्वात् दन्तस्थानं वर्तते, अकारस्य कण्ठस्थानं वर्तते, तथा च कण्ठदन्तस्थानः नाम तादृशव्यवस्थां करोति अल् इत्यादेशः इति। तथा च तव प्लस् लृकारः इत्यत्र अलादेशः भवति चेत् तवल्कारः इति रूपं सिद्ध्यति इत्यभिप्रायः। तत्र इदानीम् आदेशः अत्र द्वित्वम् आगच्छति इति वक्ति। तत्र द्वित्वं कृष्णर्धिः इत्यस्ति। कृष्णर्धिः इत्यत्र अचोरहाभ्यां द्वे इति सूत्रेण द्वित्वं भवति। कथं? कृष्णर्धिः इत्यस्ति। कृष्णर्धिः दिः इत्यत्र अल्पप्राणदकारः प्रथमं वर्तते, अनन्तरं महाप्राणदकारः वर्तते। तथा च अत्र अचोरहाभ्याम् इति सूत्रे किं वक्ति? अचपरस्य रेपहकार अचपरयोः अचपरस्य रेपहकाराभ्यां परस्य यरः द्वे वा स्तः इति। तथा च अचपरस्य अज्वर्णः नाम कृष्णा इत्यत्र विद्यमान अकारोत्तर अकारः, तस्मात् परे विद्यमान रेपहकारः, रेपः नाम कृष्णर् इत्यत्र रेपः विद्यते, तस्मात् परे विद्यमान यर्वर्णः नाम अल्पप्राणदकारः, तस्य धकारस्य द्वित्वं भवति। तथा च किं भवति? कृष्णर्धिः इति भवति। कृष्णर्धिः इति एवञ्च कृष्णर्धिः इति रूपं भवति। तत्र वक्ति झरो झरि सवर्णे इति। झरो झरि सवर्णे हलपरस्य जरः लोपः वा स्यात् सवर्णे झरि इति। अत्र झयोः अन्यतरस्याम् इति सूत्रेण अन्यतरस्याम् इत्यनुवर्तते, अर्थात् विकल्पः इत्यर्थः। एवं हलो यमां यमिलोपः इति सूत्रेण हलः यमाम् इति सूत्रेण हलः इति लोपः इति च अनुवर्तते। तथा च सूत्रार्थः एवं सम्पद्यते। हलः इति पञ्चमी वर्तते, अतः हलपरस्य झरः लोपः स्यात् वा सवर्णे झरि इति। झरः लोपः स्यात् सवर्णे झरि। तथा च हलपरस्य कृष्णर्धिः इत्यत्र किं भवति? इदानीं हलपरस्य नाम हल्वर्णः नाम रेपः, रेपात् परे विद्यमानः झर्वर्णः नाम दकारः अल्पप्राणदकारः, तस्मात् परे सवर्णझर्वर्णः विद्यते इति कृत्वा तत्र पूर्वदकारस्य लोपे सति द्विदकारं भवति। तथा च द्विदकारं भवति चेत् किं कृष्णर्धिः अर्थात् कृष्णर्धिः इति रूपं सिद्ध्यति इत्यभिप्रायः। तथा च अत्र किं किं रूपं सिद्ध्यति इति एकदा वक्ति। एवमेव झरोझरि सवर्णे इति सूत्रं, झरोझरि सवर्णे इति सूत्रं किं भवति? पुनरेकवारं प्रवर्तते। इदानीं कृष्णर्धिः इत्यस्ति। प्रथमतः द्वित्वम् अचोरहाभ्याम् इति द्वित्वं नागतम् इति चिन्तयन्तु। द्वित्वं तत्र विकल्पतया आगच्छति, अतः विकल्पतया वैकल्पिकं द्वित्वं वर्तते इति कृत्वा तत्र प्रथमं द्वित्वं न भवति इति चेत् तदा किं भवति? कृष्णर्धिः इत्यस्ति, तदा एव झरोझरि सवर्णे इति सूत्रं प्रवर्तते इति मन्यताम्। तदा झरोझरि सवर्णे इति सूत्रं भवति चेत् तदा किं भवति? हलपरस्य यरः नाम झर्वर्णस्य नाम हल् नाम रेपः, रेपात् परे विद्यमानः झर्वर्णः नाम दकारः अल्पप्राणदकारः,
तस्य लोपः भवति कदा सवर्णे झरि अर्थात् धकारः महाप्राणधकारः वर्तते। तथा च यदि लोपः भवति चेत् तदा महाप्राणधकारम् एकमेव तिष्ठति, तदा कृष्णर्धिः इति रूपं भवति। कृष्णर्धिः इति रूपं न, कृष्णर्धिः इति रूपं। तथा च एकदकारकम् एकं रूपं भवति। यदा तु लोपः न भवति, लोपस्य वैकल्पिकत्वात् तत्र अल्पप्राण एकः दकारः एवं महाप्राणदकारः अपि भवति। एवमेव यदा तु द्वित्वं भवति तदा द्विदकारं भवति एवं महाप्राणधकारः अपि भवति इति कृत्वा रूपत्रयं सिद्ध्यति अत्र इत्यभिप्रायः। तत्र तदेव वक्ति दीक्षितमहोदयः द्वित्वाभावे लोपे च लोपे सति एकदं द्वित्वाभावे यदा अचोरहाभ्यामिति द्वित्वं न भवति तदा लोपः तु भवति, झरोझरि सवर्णेति लोपः भवति, तदा एकदकारं महाप्राणधकारः एक एव तिष्ठति, तदा कृष्णर्धिः इति। एवं असति लोपे लोपः न भवति, द्वित्वलोपयोः वा द्विधम् असति लोपे लोपः न भवति। एवमेव द्वित्वलोपयोः द्वित्वम् अपि वैकल्पिकम् इत्युक्तवन्तः। अतः तदा लोपः अपि भवति चेत् द्वित्वं भवति, लोपः अपि भवति चेत् तदा द्विदकारं भवति। यद्यपि त्रिदकारं भवितव्यं परन्तु लोपः अपि भवति, द्वित्वम् आगत्य लोपः भवति। एवं सति द्वित्वे लोपे च असति, तत्र द्वित्वं भवति लोपः न भवति चेत् तदा किं भवति, द्वित्वदकारः एकः, प्रथमतः विद्यमानदकारः एकः, तस्य लोपः न भवति। एवञ्च अल्पप्राणदकारौ द्वौ महाप्राणदकारः एकः इति मिलित्वा त्रिधम् इति कथयति, त्रिधम् इति। तथा च तद्रूपमेव लिखति कृष्णर्धिः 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 इति। एवञ्च अत्र अभवत्, परन्तु तवल्कारः इत्यत्रापि कति रूपाणि भवन्ति इति वक्ति। तवल्कारः इत्यत्र 4 रूपाणि भवन्ति। तत्र कथमित्युक्ते तवल्कारः इत्यस्ति, तवल्कारः इत्यत्र यणो मयो द्वे वाच्ये इति वार्तिकात् पूर्वम् उक्तं वर्तते, वार्तिकं स्मारयामि। यणो मयो द्वे वाच्ये इति, यणो मयो द्वे वाच्ये इति तत्र यणः इति पञ्चमी मयः इति षष्ठी इति पक्षे, यणः इति पञ्चमी मयः इति षष्ठी इति पक्षे तावत् किं भवति, तत्र यणपरस्य मयः द्वे स्तः इति भवति, द्वे। तथा च यणपरस्य मयः नाम तवल्कारः इत्यत्र ल इत्यस्ति लकारः, लकारः यण्वर्णः वर्तते। यणपरस्य मयः नाम मैवर्णः नाम ककारः, ककारस्य द्वित्वं भवति। तथा च द्वित्वे सति किं भवति, तवल्ककारः इति, तवल्ककारः। तत्र द्वित्वं विकल्पं वैकल्पिकं द्वित्वं वर्तते, अतः द्वित्वं नागच्छति चेत् तवल्कारः इति रूपं भवति। एवमेव तवल्कारः इत्यत्र लकारस्यापि द्वित्वं भवति। लकारस्य कथं द्वित्वं भवति इत्युक्ते लकारस्य स्थाने अनचिचा इति सूत्रेण अचपरस्य यरः द्वे वा स्तः न तु अचि इत्युक्तत्वात् तत्र लकारः अचः नाम तव इत्यत्र विद्यमान वकारोत्तर अकारः, तस्मात् परे विद्यते लकारः, अचपरस्य यर्वर्णः नाम लकारः, तस्य द्वित्वं भवति न तु अचि इत्युक्तत्वात्। तथा च तत्र तवल्कारः इत्यत्र तव
तवल् इत्यत्र वकारोत्तर अकारः अज्वर्णः तस्य तस्मात् परे यर्वर्णः नाम लकारः तस्य द्वित्वं भवति न तु अचि अज्वर्णे परे अभावे सति तथा च तत्रापि लकारस्य द्वित्वं भवति चेत् तवलुल्कारः इति तवलुल्कारः इति तत्र द्वित्वमपि वैकल्पिकं वर्तते अनचिच इति सूत्रेण तथा च लकारस्य द्वित्वाभावेपि एकं रूपं तथा च कति रूपाणि अत्र भवन्ति इत्युक्ते चत्वारि रूपाणि भवन्ति कथमित्युक्ते लकारस्यापि द्वित्वं न भवति ककारस्यापि द्वित्वं न भवति चेत् एकलकारम् एकककारम् एकं रूपं यदा तु ककारस्य द्वित्वं भवति लकारस्य द्वित्वं न भवति ककारस्य द्वित्वं भवति लकारस्य द्वित्वं न भवति चेत् तदा एकं रूपम् अर्थात् द्विककारम् एकलकारम् इति एवमेव लकारस्य द्वित्वं भवति ककारस्य न भवति तदा तु द्विलकारम् एवम् एकककारम् इति रूपं यदा तु लकारस्यापि द्वित्वं भवति ककारस्यापि द्वित्वं भवति चेत् द्विलकारं द्विककारम् इति एकं रूपं तथा च चत्वारि रूपाणि भवन्ति इत्यभिप्रायः तथा तवल्कारः इत्यत्र रूपचतुष्टयम् इति वक्ति तदेव कारिकां कृत्वा वक्ति महर्षि दीक्षितमहोदयः कारिका वर्तते द्वित्वं लस्यैव कस्यैव नोभयोरुभयोरपि तवल्कारादिषु बुधैः बोध्यं रूपचतुष्टयम् इति द्वित्वं लस्यैव इति लस्यैव इत्यत्र लकारस्यैव इति एवकारेण ककारस्य द्वित्वं व्यावर्त्यते एवमेव कस्यैव इति ककारस्यैव द्वित्वं भवति लकारस्य न भवति इति एवकारः व्यावर्तनं करोति नोभयोः उभयोः अपि न उभयोः अपि द्वित्वं न भवति इत्यभिप्रायः उभयोः अपि इति उभयोः अपि द्वित्वं भवति इति तथा च चत्वारि रूपाणि सिद्धानि भवन्ति इति तवल्कारादिषु बुधैः बोध्यं रूपचतुष्टयं भवन्ति इति अभिप्रायः एवमेव अन्यत् सूत्रं वर्तते वृद्धिरेचि इति वृद्धिरेचि अत्र वृद्धिः एचि इति द्विपदात्मकं सूत्रं वर्तते आत् एचि परे वृद्धिः एकादेशः स्यात् इति अभिप्रायः सूत्रस्य तत्र वृद्धिः एचि इत्यत्र अस्मिन् सूत्रे अवर्ण आद्गुणः इत्यत्र विद्यमान आत् इति अनुवर्तते तथा च एचि इति सूत्रे एव वर्तते तथा च आत् एचि परे वृद्धिः एकादेशः स्यात् इति अवर्णात् एचि परे वृद्धिः एकादेशः इति गुणापवादः इत्यभिप्रायः अत्र कृष्णा एकत्वम् इत्यस्ति कृष्णा एकत्वम् इत्यत्र किं भवति कृष्णा इत्यत्र अकारः वर्तते एकत्वम् इत्यत्र एकारः वर्तते तथा च अनयोः एकः वृद्धिः नाम वृद्धिसम्नकवर्णः आदेशः वृद्धिसम्नकवर्णः नाम तत्र वृद्धिरादैच् इति सूत्रे उक्तवन्तः आकारः ऐकारः औकारश्च तथा च ऐकारः स्थानसाम्यात् आकारस्य एवं एकारस्य च स्थानं कण्ठतालुस्थानं वर्तते इति कृत्वा तत्र ऐकारः आदेशः आगच्छति कृष्णैकत्वम् इति एवमेव गङ्गौगः देवैश्वर्यं देव ऐश्वर्यं कृष्ण औत्कण्ठ्यम् इत्यादिषु ऐकारः औकारः आदेशः भवति इति अत्रापि पूर्वमेव उक्तं वर्तते मया तत्र व्याख्यानं कृतं वर्तते अपवादः नाम कः इति अपवादः इत्युक्ते अपवादः प्रबलसूत्रं भवति प्रबलं भवति तत् कुतः इत्युक्ते निरवकाशत्वात् अपवादत्वं सम्पद्यते अत्र यद्यपि गुणापवादः इति वक्ति अत्र अवर्णात् अचिपरे गुणः आदेशः स्यात् इति गुणः एकः गुणः आदेशः स्यात् इति पूर्वमुक्तवन्तः अत्रापि कृष्ण एकत्वम् इत्यवस्थायां कृष्ण इत्यत्र नकारोत्तर अकारः वर्तते परे एकत्वम् इत्यत्र एकारः तथा च अज्वर्णः परे वर्तते इति कृत्वा अत्रापि किं स्यात् गुणः स्यात् यदि गुणः स्यात् यद्यपि गुणस्य तावत् अवकाशः
अन्यत्रापि विद्यते रमा ईशः इत्यत्र उप इन्द्रः इत्यत्र सर्वत्रापि गुणस्य अवकाशः विद्यते परन्तु वृद्धिरेचि इति सूत्रस्य अवकाशः तावत् येज्वर्णे परे एव विद्यते परन्तु अत्रापि यदि गुणस्य एव प्रवृत्तिः स्यात् तर्हि इदं सूत्रं व्यर्थं स्यात् सूत्रमिदं व्यर्थं स्यात् अतः निरवकाशः स्यात् निरवकाशत्वात् अपवादः भवति अपवादः नाम येन नाप्राप्ते यो विधिः आरभ्यते सतस्य अपवादः अर्थात् येन नाप्राप्ते कृष्ण एकत्वम् इत्यत्र येन नाप्राप्ते आद्गुणः इत्यनेन न अप्राप्ते यः विधिः आरभ्यते वृद्धिरेचि इति विधिः आरभ्यते सः विधिः अर्थात् वृद्धिरेचि इति विधिः तस्य अर्थात् आद्गुणः इत्यस्य अपवादः अतः अपवादत्वात् अत्र किं भवति वृद्धिरेव भवति न तु गुणः इत्यभिप्रायः एवम् अवगतं वा हाँ एवम् अद्य एतावदलं श्वः पुनः कुर्मः उत्तरम् अग्रे सूत्रं भवतु व्यासाय भवनाशाय